भविष्यपुराणम् उत्तरपर्व षट्पञ्चाशदधिकशततमोऽध्यायः। काञ्चनधेनु दानविधिवर्णनम्। श्रीकृष्ण उवाच। अतः परं प्रवक्ष्यामि राजन् काञ्चनधेनुका यां दत्त्वा सर्वपापेभ्यो मुच्यते नात्र संशयः। सुरापो ब्रह्मः गोघ्नो भीरुर्भग्नव्रतोऽपि वा गुरुघाती स्वसृगामी परदाररतश्चयः। मुच्यते पातकैः सर्वैर्दत्त्वा काञ्चनधेनुकां संशुद्धस्य सुवर्णस्य 50 फलिकां शुभाम्। अर्धेन वा प्रकुर्वीत शक्त्यवान् नृपसत्तमा उखां पश्चिमभागे तु दृष्टकुक्षिपयोधरां विभक्ताङ्गीं सुजघनां सुमनोहरकर्णिकां सर्वरत्नविचित्राङ्गीं करयेत् कपिलां शुभां। चतुर्थेन तु भागेन वत्सं तस्य प्रकल्पयेत् रौप्यघटां च दत्त्वा तु कौशेयपरिवारितां ताम्रशृङ्गीं तथा कुर्यात् वैडूर्यमयकम्बलां मुक्ताफलमये नेत्रे वैद्रुमी रसना तथा। कृष्णाजिने गुडप्रस्थं तत्रस्थां कारयेच्छुभाम्। कुम्भाष्टकसमोपेतां नानाफलसमन्वितां तथाष्टादश धान्यातपत्रोपानद्युगान्वितां भाजनं वसनं चैव ताम्रदोहनकं तथा। दीपकान्नादिलवणशर्कराधान्यकान्वितां प्रदद्याद् ब्राह्मणं पूज्य वस्त्रैराभरणैः शुभैः। स्नातप्रदक्षिणीकृत्य धेनुं सर्वाङ्गसंयुतां गुडधेनूक्तमन्त्रैश्च आवाह्य प्रतिपूज्य च। त्वं सर्वदेवगणमन्दिरभूषणासि विश्वेश्वर त्रिपथगोधदे पर्वतानां श्रद्धाम्बुतीक्ष्णशकलीकृतपातकौघः प्राप्नोति निर्वृतिमतीव परां नमामि। लोके यतेप्सितफलार्थविधायिनी त्वाम् आसाद्य को हि भयभाग् भवत्येह संसारदुःखशमनाय यतस्त्वकामास्त्वां कामधेनुमिति वेदविदो वदन्ति। एवमामन्त्र्य तां धेनुं विप्राय प्रतिपादयेत् स दक्षिणोपस्करां च प्रणिपत्य क्षमापयेत्। दानकाले तु ये देवास्तीर्थानि मनवस्थिता शरीरे निवसन्त्यस्यास्ताञ्छृणुष्व नराधिप। नेत्रयो सूर्यशशिनो जिह्वायां तु सरस्वती दन्तेषु मरुतो देवाः कर्णयोश्च तथाश्विनो। शृङ्गाग्रौ सदा चास्य
शृङ्गाग्रगौ सदा चास्य देवो रुद्रपितामहो गन्धर्वाप्सरसश्चैव कुकुद्देशं प्रतिष्ठितः कुक्षौ समुद्राश्चत्वारो योनौ त्रिपथगामिनी ऋषयो रोमकूपेषु अपाने वसुधास्थिता अन्त्रेषु नागाविज्ञेयाः पर्वताश्चास्थिषु स्थिताः धर्मकामार्थमोक्षास्तु पादेषु परिसंस्थिताः हुङ्कारे च चतुर्वेदाः कण्ठे रुद्रप्रतिष्ठिताः पृष्ठभागे स्थितो मेरुर्विष्णुः सर्वशरीरगः एवं सर्वमयी देवी पावनी विश्वरूपिणी काञ्चनेन कृतधेनुः सर्वदेवमयी स्मृता यो दद्यात् तादृशीं धेनुं सर्वदानप्रदो हि सः कर्म भौमो हि मर्त्यानां दानमेतत् सुदुर्लभम् तस्माद्देयमिदं शक्त्या सर्वकल्मषनाशनम् पावनं तारणं चैव कीर्तिदं शान्तिदं तथा वर्षकोटिशतं साग्रं स्वर्गलोके गतो नरः नारी वा पूज्यते देवैर्विमानवरमास्थिता गन्धर्वै गीयमाणस्तो पुष्पैर्मालाविभूषितैः सर्वाभरणसम्पन्नः सर्वद्वन्द्वविवर्जितः स्वर्गे स्थित्वा चिरं कालं ततो मर्त्येऽभिजायते आधिव्याधि विनिर्मुक्तो रूपवान् प्रियदर्शनः एवं नरो वा नारी वा दत्त्वा दानमिदं भुवि सर्वान् कामान् अवाप्नोति जायमान पुनः पुनः आमन्त्र्य साधुकुलशील गुणान्विताय विप्राय यः कनकधेनुं इमां प्रदद्यात् प्राप्नोति सिद्धमुनिकिन्नरदेवजुष्टं कन्याशतैः परिवृतं पदमिन्दुमौलेः कन्याशतैः परिवृतं पदमिन्दुमौलेः इति श्रीभविष्ये महापुराण उत्तरपर्वणि श्रीकृष्णयुधिष्ठिरसंवादे सुवर्णधेनुदानव्रतविधिवर्णनं नाम 55 उत्तरशततमोऽध्यायः।